पुरदकथानुकरवै पुरवैरितविमर्तपुलगाङ्कितलतां पुनतीं काञ्जीदेशं पुष्पायुतवीर्यसरसपरिपाटीं पुण्या काभिपुरन्द्री पुङ्कितकन्दर्पसम्पतावपुषा पुलिनचरीकम्पायाः पुरमतनं पुलगणिच्चुलितं गुरुते। तनिमाद्वैतवलग्नं तरुणारुणसम्प्रतायदनुलेखं तडसीमनिकम्पायाः तरुणिमः सर्वस्वम् आत्यमत्राक्षं पौष्टिककर्मविभागं पौष्पचरं सविदसीम्निकम्पायाः अत्राक्षमात्तयौवनम् अप्युतयं कञ्चिदर्थससिमौलेः। समश्रितकाञ्चीदेशे सरसिजतौर्भाग्यजाग्रदुत्तंसे संविन्मये विलिये सारस्वतपुरुषकारसाम्राज्ये। मोतितमधुकरविशिखं स्वातिमसमुताय सारकोदण्डम् आतृतकाञ्चीकेलनम् आदिमं मारुण्यपेतमाकलये। उररीकृतकाञ्चीपुरीम् उपनिषतरविन्दगुहरमतोताराम् उन्नम्रस्तनकलसीम् उत्सवलहरीम् उभाष्मगे चम्पोः। येन शिशु दीर्घलोचनं येन परिबन्ति सन्ततं न जतां येहाम्रनाथ जीवितं एवं पतदूरमेकवलम्बे। शमयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुतौ मग्नाः। कुदुकजूषी काञ्चीदेशे कुमुदतबोरासिपागचे करिते गुरुते मनोविहारं कुलगिरिपरिपृढकुलैकमणिदीपे। वीक्षे महिकाञ्चीपुरे विपुलस्तनकलसकरिमपरवसितं वितृमशखसरदेहं विप्रमशमवायसारसन्नाहं। गुरुविन्दगोत्रगात्रं कूलचरं कमभिनौमि कम्पायाः कूलङ्कषकुशकुम्भं कुसुमायुधवीर्यसारसम्प्रम्पं। कुट्मलितकुचकिचोरैः गुर्वाणैः काञ्चीदेशसौहार्दं कुङ्कुमच्चोणैर्निशितं कुचलपतं शम्भुसुकृतसम्पारैः। अङ्गितकसेन केनसितु अन्दङ्गरनौषधेन कमलानाम् अन्तःपुरेण सम्पोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम्। उरररी करोमि सन्ततम् ऊष्मलपालेन लालितं पुंसा उपकम्पमुसितकेलनम् उर्वीधरवंशसम्पतुन्मेषम्। अङ्गुरितस्तनकोरकम् अङ्गालङ्कारमेकसूतपतेः आलोके महि कोमलम् आगमसंलाभसारयादार्त्यम्। पुञ्जितः। करुणमुदञ्चित सिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्चरितं मृदुलहासं पिञ्जरधनुरुसिबिनाकिमूलधनम् लोलहृतायोऽस्मि सम्पोः लोचनयुकलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकर सहस्रशिखुरैः मदनाकमसमयदीक्षितकटाक्षैः मण्डितकम्बाधीरैः मङ्गलकन्दैर्ममास्तु सारोप्यम् वदनारविन्दवक्षो वामाङ्कतडीव संवती भूता पुरुषत्रितये त्रेता पुरन्त्रिरूपात्ममेव कामाक्षी। श्रीमहापेरियवाचरणं श्रीमहापेरियवाचरणं श्रीमहापेरियवाचरणम्।